पञ्चचत्वारिंशत् सर्गः सप्तमन्त्रिपुत्रवधः। ततस्ते राक्षसेन्द्रेण चोदिता मन्त्रिणां सुताः निर्ययुर्भवनात् तस्मात् सप्ताची वर्चसः महाबलपरिवारा धनुष्मन्तो महाबलाः कृतास्त्रास्त्रविदां श्रेष्ठा परस्परजयैषिणः हेमजालपरिक्षिप्तैर्ध्वजवद्भिः पताकिभिः तोयदस्वन निर्घोषे वाजियुक्तैर्महारथैः तप्तकाञ्चन चित्राणि चापान्यमित विक्रमाः विस्फारयन्तः संहृष्टास्तडिद्वन्त इवाम्बुदाः जनन्यस्तु ततस्तेषां विदित्वा किङ्करान् हतान् बभूवुः शोकसम्भ्रान्ताः सबान्धव सुहृज्जनाः ते परस्पर संघर्षात् तप्तकाञ्चनभूषणाः अभिपेतुर्हनुमन्तं तोरणे समवस्थितं सृजन्तो बाणवृष्टिं ते रथगर्दितनिस्वनाः वृष्टिमन्त इवाम्भोदा विचेरुर्नैऋताम्बुदाः अवकीर्णस्ततस्ताभिर्हनुमाञ्छरवृष्टिभिः अभवत् संवृताकारः शैलराडिव वृष्टिभिः सशरान् मोघयामास तेषामाशु च कविः ततवेगं च वीराणां विचरन् विमलेम्बरे ततैक्रीडन् धनुष्मद्भिर्व्योम्नि वीरप्रकाशते धनुष्मद्भिर्यथा मेघैर्मारुतः प्रभुरम्बरे सकृत्वा निनदं घोरं त्रासयंस्तां महाचमूं चकार हनुमान् वेगं तेषु रक्षसु वीर्यवान् तलेनाभ्यहनत् कांश्चित् पद्भ्यां कांश्चित् परन्तपः मुष्टिनाभ्यहनत् कांश्चिन् नखैः कांश्चित् व्यधारयत् प्रममाथोरसा कांश्चित् ऊरुभ्याम् अपरान् कपिः केचित् तस्य निनादेन तत्रैव पतिता भुवि ततस्तेष्ववसन्नेषु भूमौ निपतितेषु च तत्सैन्यमगमत् सर्वं दिशो दश भयार्दितं विनेदुर्विस्वरं नागा विपेतुर्भुवि वाजिनः भग्ननीरध्वजच्छत्रैर्भूश्च कीर्ण अभवद्रथैः स्रवता रुधिरेणात् स्रवन्त्योदर्शितापति विविधैश्च स्वरैर्लङ्का ननाद विकृतं तदा स तान् प्रवृद्धान् विनिहत्य राक्षसान् महाबलश्चण्डपराक्रमः कविः युयुत्सुरन्यैः पुनरेव राक्षसैः तदेव वीरो अभिजगाम तोरणम् इति श्रीमद् रामायणे सुन्दरकाण्डे 45 सर्गः।